सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अंकुरः एव सारदर्शी। अध्यापकः गणितपाठं बोधयति स्म। छात्राः अवधानेन शृण्वन्ति च। अध्यापकः अवदत्, पञ्चफलानि पञ्चबालकेभ्यः समानतया ददामि चेत् एकैकः अपि बालकः एकं फलं प्राप्नोति। 80 बालिकाभ्यः 80 पाटलपुष्पाणां वितरणं समानतया करोमि चेत् एकैका अपि बालिका एकं पुष्पं प्राप्नोति। 100 जनेभ्यः 100 फलानि समानतया वितीर्यन्ते चेत् एकैकः अपि एकं फलं प्राप्नोति। एतस्मात् स्पष्टं यत् या कापि संख्या तयैव संख्यया भाज्यते चेत् भागलब्धम् एकं भवति इति। न तत्र व्यत्यासः। मास्तु अत्र सन्देहः इति। तदा अन्तिमात् आसनात् कश्चन बालकः उत्थाय, आचार्य, मनस्तु मे संशयमेव गाहते इति अवदत्। कः सन्देहः भवतः? पृच्छतां कामम् इति अवदत् अध्यापकः। आचार्य, शून्यमपि काचित् संख्या ननु? शून्यं शून्येनैव भाज्यते चेत् उत्तरम् एकं न भवति। प्रत्युत् उत्तरं भवेत् शून्यम् इत्येव। शून्यं शून्येन गुणितं चेत् अपि उत्तरं भवेत् शून्यम् इत्येव। संकलनं कुर्मः चेदपि उत्तरं शून्यं। शून्यं शून्येन व्ययीक्रियते चेदपि शून्यमेव उत्तरं ननु? उत्तरम् एकम् इति न भवेत् एव। शून्यसंख्ययाः वैचित्र्यम् इदमिति भाति मे मनसि इति अवदत् छात्रः। तस्य तार्किकीं वादसरणिम् अविज्ञाय केचन छात्राः उपहासं कृतवन्तः। परन्तु अध्यापकः स्तब्धः जातः। निर्विण्णचेतस्कः सः अचिन्तयत्, अयं बालकः अस्ति असामान्यमेधावी। भाविषु दिनेषु अयं नूनं महागणितज्ञः भवेत् इति। सत्यम्, अयमेव महागणितज्ञः भारतीयकीर्तिपताकारूपः श्रीनिवासरामानुजमहाशयः। श्रीनिवास अय्यङ्गार्यः कोमलाम्बाळ् इत्यनयोः सुपुत्रः अयम्।